Hari Om Tat Sat. हम आइ ई नेपाल लगायत समस्त विश्वमे जे महामारी अछि कोरोना, एहि कोरोनाके निवारण हटेबाक उद्देश्यसँ आ नेपाल लगायत सम्पूर्ण विश्वक सुरक्षाक लेल से हम आइ किछु अपन बात सब कहब। दुर्गा सप्तशती मार्कण्डेय पुराण अन्तर्गत से हिन्दू धर्मक सर्वमान्य ग्रन्थ छी। एहिमे भगवती दुर्गाक कृपाक सुन्दर इतिहासक साथ बड़का बड़का गूढ़ साधन रहस्य भरल पड़ल ई दुर्गा सप्तशती छी। कर्म, भक्ति आ ज्ञानक त्रिविध मन्दाकिनी बहबऽवला ई ग्रन्थ भगवतीक भक्तके लेल लेल कल्पनात्मक वाञ्छा कल्पनात्मक छी। सकाम निष्काम दू तरहक भक्त होइत छथि। तीनू तरहक लोकक लेल एकर सेवनसँ मनोभिलक्षित दुर्लभतम वस्तु सहजसँ हमसभ पाबि रहल छी, पाबैत छी। भगवती दुर्गा पाठक आरम्भमे देवी प्रपन्ना देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। ई महानतम श्लोक से उल्लेख अछि। अर्थात एहि श्लोकके अर्थ छियै जे हे भगवती देवी, अहाँ चर अचर सब तरहक लोकके, मानव समाजके, सब समस्त जीव जन्तुके सुरक्षा रक्षाके लेल अहाँ से सक्षम छी। एहि तरहक एहि श्लोकक भाव छै। तैँ ई आदिमे एहि तरहक बात उल्लेख कयल गेलैए। एहन मनोभावनावला ग्रन्थ सब तऽ दुनिआँमे बहुत छै, लेकिन एहन चर अचर सभक सुरक्षाके लेल जे बात सब एहिमे लिखल छै ताहिसँ बुझा पड़ैए जे ई भगवतीके महानतम देन छियै। आब हम ई महामारीके सम्बन्धमे से किछु बात राखब। ओ महामारी जे सम्पूर्ण संसारमे एखन कोरोना अछि, तऽ हम नेपालवासी छी। नेपाल यद्यपि एकटा छोट देश छै, परन्तु मानवताके नाते एहिठामक जे वीर बहादुर सेना सब छै ताहिसँ सम्पूर्ण विश्व एकरासँ परिचित अछि। अस्तु, हम ओ महामारी नाशके वास्ते मन्त्र एकटा जे दुर्गामे उल्लेख छै से पहिने कहै छी। ओ एना छै: जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। ई महामारी नाशक लेल ई बड़ा भारी मन्त्र छै। एकरा यदि सम्पूर्ण पाठ कए कऽ सम्पूर्ण संसार करय तऽ ई महामारी तुरन्त नाश होइके सम्भावना देख रहल छी। दोसर छै जे विश्वव्यापी जे विपत्ति छै ई कोरोना, एकरा नाशके लेल दोसरो एकटा श्लोक छै। ओष्यै देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। एहि तरहक अनेको से मंत्र सब दुर्गामे छै, तऽ एकर व्यवहार करक चाही। हम आइ ओहि भावनासँ नेपाल यद्यपि इहो एहि रोगसँ आक्रमित अछि, तैँ लऽ कऽ हमर इच्छा भेल जे कोनाके भगवती एकरा अलग करथिन, सबसँ दूर कऽ देथिन, एकर रोग नाश कऽ देथिन, एहि देशमे नहि रहै, संसारोमे नहि रहै। ताहि लए कऽ हम से एकटा से दुर्गाके चारिम अध्यायके पाठ जे इन्द्रादि देवता लोकनि से पाठ कऽ के दुःखके अवस्थामे सुखी भेल छलाह, ओहि चारिम अध्यायके पाठ हम से आइ से पाठ करब आ ओहि पाठक सङ्गे हम अपन हमर देशक जे एखुनका वर्तमान से नेपाल सरकार छथि, ओ नेपाल सरकार सेहो से अपन उद्देश्य जे छनि हुनकर पूर्ति होनि, हुनकर विकास होनि, हुनकर उन्नति होनि, सर्वथा ओ से सफल रहथि। ओहो उद्देश्यसँ हम से ई पाठ करऽके लेल चाहै छी। ओ पाठ एना छै, आब हम ओ पाठ करब। चारिम अध्याय। जासि स्वयं सुकृतिनां भवने लक्ष्मी पापात्मनां कृतधियां हृदये बुद्धि श्रद्धा सतां कुलजना प्रभवस्त्र लज्जा तां त्वां नतास्म विदधातु शुभानिशानः। इन्द्रादि देवता लोकनि जे ओ स्तुति केने छलाह जे अपन हुनकर दुःख नष्ट भऽ गेलनि, तैँ हेतु हमहूँ आइ से अपना देशक लेल, अपना समाजक लेल, जनता जनार्दनके कल्याणार्थ, सम्पूर्ण विश्वक रक्षार्थ से हम ई चतुर्थ अध्याय पाठ कऽ रहल छी। ओम कालाभ्राभां कटाक्षे ललिकुलभयदां मौलिमध्येन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमत्करेरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्याये दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामैः। ई ध्यान थिक भगवती के। आब मंत्र पाठ कऽ रहल छी। ओम ऋषिवाच शक्रादयस्तुर्गणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टुवः प्रणति नम्र शिरोधरांशा वाग्भिप्रहर्कपुलकोद्गमचारुदेहा देव्या ददा तत्मितं जगदात्मशक्त्या निःशेष देवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेव महर्षि पूज्यां भक्त्या नतात्मविदधातु शुभानुशानः तस्याः प्रभावमतुलं भगवान् अनन्तो ब्रह्मारश्च नहि वक्तुमलं बलं च सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभयस्य मतिं करोतु। दास्त्री स्वयं सुकृतिनां भवनेक्षलक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां नतासु परिपालय देवि विश्वं। किं वर्णयां तव रूपमचिन्त्यनेतत् किञ्चाति वीर्तमसुरक्षाय कारिभूरि किञ्चाहवेषु चरितानि तवाद्भुतानि सर्वेषु दिव्यसुरदेवगणादिकेषु हेतुस्तमस्तजगतां त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूत मव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रजाति सकलेषु मखेषु देवी। स्वाहा शिवै पितृगणस्य च तृप्तिहेतु रुचादशे त्वमत एव ननैः स्वधा च जामुक्तिहेतुरविचिन्त्य महाव्रता त्वमभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभुरस्तु समस्तदोषैर्विद्यासि सा भगवती परमा हि देवी। शब्दात्मिका सुविमलार्घजुखान्निधानमुद्गीतरम्य पदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री। मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागर नवरसङ्गा श्रीः कैटभारिहृदयैककृताधिभाषा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईखत्सहासमबलं परिपूर्णचन्द्र बिम्बानुकारिकर्कोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहितमात्तरुखा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं भ्रुकुटीकराल मुद्यच्छशाङ्कसदिशच्छविजन्न सद्यः प्राणान्मुमोच महिषस्तदतीव चित्रं कैर्जीव्यते कुपितां तकदर्शनेन। देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसिको भवती कुलानि विज्ञातमेतदधुनैव जलस्थमेतन्नीतं बलं सुविपुलं महिषासुरस्य। ते सम्मता जनपदे कुलनानि तेषां च संक्षिमतशीलति धर्मवर्गः धन्याश्च एव निभृतात्मभृत्यदारा तेषां सदाभ्युदयदा भवति प्रसन्ना। धर्म्यानि देवि सकलानि सदैव कर्म रत्यादृतः प्रतिदिनं सुकृती करोति स्वर्गं प्रयाति ततो भवति प्रसादाल्लोकत्रयैव फलदानन देवी। दुर्गे स्मृता हरसि भीतिमशेखजन्तो स्वस्थैः स्मृता मतिमतीव शुभां ददासि। दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदा द्रचित्ता एभिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं संग्राममृत्युमधिगम्य दिवं प्रजान्तु मत्प्येतु नूनमहितान् विनिहंसि देवि। दृष्ट्वैव खिन्न भवति प्रकरोति भस्म सर्वासुरान् नरिहुतप्रहिरोखि सहस्रं लोकान् प्रयान्तु विभुवोऽपि शस्त्रभूता इत्थं मतिर्भवति ते क्वपि साध्वी। खड्गप्रभानकर्मिस्फुरैस्तथोग्रैः शूलाग्निकान्तिनिभेन दिशोऽसुराणां जन्नागता विलयमं सुमतिन्दुखण्ड योग्याननं विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदभिचिन्त्यमतुल्यमन्यैः वीर्यं च हन्ति हृतदेव पराक्रमाणां वैरिक्ष्वपि दया त्वेत्थं केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकारितिहारि कुत्र चित्ते कृपासमरनिष्ठुरता दृष्ट्वा त्वज्जेव देवि वरदे भुवनत्रयेऽपि ते लोकमे तदखिलं रिपुनाशनेन त्रातुं त्वया समरमूर्धन्यतेऽपि हत्वा नीतादिवं रिपुगणा भयमाप्यपास्तमस्माकमुन्मत्सुरारिभवन्नमस्ते शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानिस्वनेन च प्राच्यां रक्ष प्रतीच्यां चण्डिके रक्ष दक्षिणे भ्रामरेणात्मशूलस्य उत्तरस्यां तथेश्वरि। सौम्यानि जानि रूपाणि त्रैलोक्ये विचरन्ति ते जानि चात्यर्थघोराणि ते रक्षास्मंस्तथा भुवं खड्गशूलगदादीनि जानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् लक्ष सर्वतः हरिर्वाच। एवं स्तुता सुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तुधूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान्। देव्युवाच। व्रियतां तिरसा सर्वे तदस्मत्तोऽभिवाञ्छितं। देवाऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते ददयन्निहतः शत्रुरस्माकं महिषासुरः। दधिचापि बरो देयः तयास्माकं महेश्वरी संस्मृता संस्मृता त्वन्नो हिंसेथा परमापदा। दस्मर्त्यस्तवैरेभि त्वां स्तोक्ष्यत्यबलानने तस्य वित्तर्धिविभवेर्धनदारादिसम्पदां वृद्धये स्मत्प्रपन्नात्मं भवेथा सर्वदाम्बिके। ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः। तथेत्युक्त्वा भद्रकाली बभूवां तर्हिता नृप इत्येतत् कथितं भूप सम्भूता सा तथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी। पुनश्च गौरी देहात् सा समुद्भूता तथा भवत् तद्वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भा रक्षणाय च लोकानां देवानामुपकारिणी। चक्षुरुक्मया ख्यातं तथा वत् कथयामि ते। ह्रीं ओम। ई चारिम अध्याय हम पाठ कयलहुँ। हमर जे मनोभावना अछि जे समस्त नेपाल के समस्त जन सरकार सहित सरकारक मनोभावना के जे इच्छा छै जे जल्दी हमरा देशसँ ई कोरोना भागि जाय, ओहि उद्देश्यसँ हमहूँ ई पाठ आइ से कयलहुँ आ समस्त नेपालके जनता जनार्दनके कल्याण होय आ सङ्गहि सम्पूर्ण विश्व सेहो सुरक्षित हुए, एहि भावनासँ हम ई पाठ इन्दिराजी लोकके जहिना सुख सुविधा भेटलनि तहिना हमरो सरकारके से कल्याण होय। सरकारक सङ्गे जनता जनार्दन सब अपन मनके जे डर छै ताहिसँ मुक्त भऽ जाइत आ सबगोटे सब काजमे लागि जाय, जुटि जाय, देशके विकास होय आ की नाम छै समस्त जनता सभके विकास सेहो सङ्गहि सरकार जेना कऽ रहल छथि तहिना विकासमे लागल रहथि, ई हमर इच्छा अछि। एहि तरहेँ हम ई चारिम अध्यायके पाठ से इच्छानुकूल कयलहुँ आ एहिसँ हमरा मनक इच्छा जे छल जे भगवान कहुना भगवती सबके कल्याण करथि से होय, एहि इच्छा व्यक्त करैत अपन ई चारिम अध्यायके पाठ हम सम्पन्न कयलहुँ। ओम श्री दुर्गार्पणमस्तु, श्री जगदम्बार्पणमस्तु। जगदम्बाके नाम लैते देरी सब दुःख भागि जाइ छै से हमरा बुझल अछि, तेँ हम बारम्बार जगदम्बा जगदम्बा करैत छी। सबगोटे जगदम्बाके स्मरण करी आ भगवतीके कहियनि आ ई कोरोनासँ हमसब सब मुक्त भऽ जाय।